श्री गणेशाय नमः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच, प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुः कामार्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचंद्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशायतानि नामानि त्रिसंध्यं यः पठेन्नर न च विघ्नभयं तस्य सर्वसिद्धिकरप्रभो। विद्यार्थी लप्ते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लप्ते पुत्रान्, मोक्षार्थी लभते गतिं। जपेत् गणपतिं स्तोत्रं षड्भिर्माशे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री संकटनाशं गणेश स्तोत्रं संपूर्णं। श्री गणेशार्पणमस्तु।